श्रीसीतारामस्तोत्रम् अयोध्यापुरनेतारं मिथिलापुरनायिकाघवाणमलङ्कारं वैदेहानमलङ्क्रियां रघुणां कुलदीपञ्च निमिनां कुलदीपिकां सूर्यवंशसमद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपते वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणाम् चन्द्राकान्ताननाम्बोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनार्द्रभुजामद्यं कुङ्कुमार्द्रकुचस्तिलिं चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकाम् शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिबं रामं कार्तस्वरूपमप्रभां दिव्यसिंहासनासीनं दिव्यस्वर्गस्त्रभूषणाम् अनुक्षणं कटक्षाभ्यम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पति इमौ युवां प्रणमाम्याहं भजामद्य कृतार्तमाम् अनेन स्तौति अस्तुत्यं रामं सीतं च भक्तितः तस्य तौ तनुतां पुण्याः सकलार्तदः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतम् अनुमतः पुण्यं स्तोत्रं सद्यो विमुक्तिदं ह्यपठेत् प्रातरुत्ताय सर्वान् कामनवाप्नुयात् इति अनुमत्कृतसीतारामस्तोत्रं सम्पूर्णम्